येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनेये नमः। श्रौत्रादन्ति च नैर्गुण्यैर्महर्षिविदहर्दिवं तोष्टूयम् अनोप्यगुणौ भुर्विजेतेतराम्। इदानीं मृषस्तितिक्षायाम् इति सूत्रपर्यन्तम् अस्माभिः पूर्वं दृष्टमस्ति। अद्य उदुपदात् भावादिकर्मणोरन्यतरस्याम् इति सूत्रात् पठामः। उदुपधात् भावादिकर्मणोः अन्यतरस्याम् इति पदच्छेदः त्रिपदम् इदं सूत्रम्। उदुपधात् इति पंचमी विभक्ति एकवचनं, भावादिकर्मणोः इति सप्तमी विभक्ति द्विवचनम्, अन्यतरस्याम् इति विभक्ति प्रतिरूपकम् अव्ययम्। उत् उपधा यस्य सः उदुपधः बहुव्रीहि समासः, तस्मात् उदुपधात्। भावश्च आदिकर्म च भावादिकर्मणि तयोः भावादिकर्मणोः अन्यतरस्याम् इति। अत्र नक्त्वा सेट् इत्यतः सेट् इति न इति अनुवर्तते। असंयोगाल्लिट् इति सूत्रात् कित् इति अनुवर्तते। निष्ठा शेङ् स्विदिमिदि क्ष्विदि धृषः इति सूत्रात् निष्ठा इति अनुवर्तते। एवञ्च उदुपदात् भावादिकर्मणोरन्यतरस्याम् इति सूत्रस्य अर्थः इत्थं फलति। उदुपदात् परा भावादिकर्मणोः सेट् निष्ठा वा किन्न स्यात् इति। उत् इति तपरकरणं कृतं, ह्रस्व उकारः विवक्षितः। अलोन्त्यात् पूर्व उपधा इति सूत्रेण उपधा संज्ञा विधीयते। उपधायां ह्रस्व उकारः भवेत्। उत् उपधा यस्य सः उदुपदः। उपधायाम् उकारः भवेत्। तत्र क्ता प्रत्ययः नाम निष्ठा प्रत्ययः भावे अथवा आदिकर्मणे भवेत्। आदिकर्म इत्युक्ते कर्म आरब्धं न समाप्तम् इत्यर्थः। तथा अस्ति चेत् सः धातुः सेट् चेत् तदा तत्र निष्ठा कित् विकल्पेन भवति। यद्यपि निष्ठा क्तवतु इति एतयोः प्रत्यययोः निष्ठा इति संज्ञा कृता वर्तते, यद्यपि तौ द्वौ प्रत्ययौ स्वयं कितौ स्तः। इदानीं तस्य विकल्पेन कित्व अभावत्वम् अनेन सूत्रेण विधीयते। तर्हि उदाहरणं पश्यामश्चेत् द्युतितं ज्योतितम् इति वर्तते। द्युतदीप्तौ इति धातुः अयं भ्वादिगणे वर्तते। तस्मात् धातोः निष्ठा इति सूत्रेण क्त प्रत्यये अर्धधातुक इत्यनेन इडागमे द्युत् इत इति अस्ति। इदानीं द्युत् उपधायां लघुपदः वर्तते, अतः पुगन्त इत्यनेन गुणे प्राप्ते ङिति च इत्यनेन निषिध्यते। नित्ये निषेधे प्राप्ते उदुपदात् भावादिकर्मणोरन्यतरस्याम् इति सूत्रेण विकल्पेन कित्वं निषिध्यते, विकल्पेन कित्वं निषिध्यते एवं। पश्यतु अत्र द्युत् उपधायाम् उत्तस्ति ह्रस्वकार उकारः, सेट् क्ता अस्ति, अतः विकल्पेन तस्य कित्वम् अस्ति चेत् गुणः न भवति, ङिति च इत्यनेन निषिध्यते। कित्वं यदि नास्ति तदानीं पुगन्त इत्यनेन गुणे ज्योतितम् इति रूपं सिद्ध्यति। द्युतितं ज्योतितम् एतत्तु भावे उदाहरणम्। एवमेव मुदितं मोदितं साधुना, द्युतितं ज्योतितं मुदितं मोदितं साधुना इति वर्तते। मुदहर्षे इति धातुः अयमपि भ्वादावेव पठितः। मुद् त मुद् इत मुदिता मुदितं। कित् अस्ति चेत् मुदितं, कित् नास्ति चेत् मोदितम् इति। आदिकर्मणः उदाहरणं प्रद्युतितः प्रज्योतितः इति प्रक्रियापूर्ववदेव। एवं प्रमुदितः प्रमोदितः साधुः। यद्यपि आदिकर्म अस्ति चेत् तत्र आदिकर्मणि क्तः कर्तरि च इति सूत्रेण अयं क्ता प्रत्ययः कर्तरि भवति, चात् भावकर्मणोरपि भवति, तत् अवगन्तव्यम्। प्रद्युतितः प्रज्योतितः मुदितः प्रमोदितः साधुः। इदानीं सूत्रे विद्यमानानां दलानां पदानां प्रयोजनं कथ्यते। उदुपधात् किम् इति। उदुपधात्
इति नास्ति चेत् भावादिकर्मणोरन्यतरस्याम् इति सूत्रं फलति। कः अर्थः? भावादिकर्मणोः सेड्निष्ठायाः वा किन्न स्यात् इति। तदानीं विदितम् इत्यत्र दोषः। तथा हि विदितं विदिज्ञाने इति धातुः अयं धातुः अदादिगणे पठितः। अतः तत्र त प्रत्यये विदित्त इति स्थिते इदानीम् अयं भावे विहितः वर्तते प्रत्ययः। अतः भावे विद्यमान भावे सेण्निष्ठा वा किन्न स्यात् इति कित्वं विकल्पेन निषिध्येत। तन्मा भवतु इत्येतदर्थम् उदुपदात् इति उक्तम्। उदुपदात् इति उक्तत्वात् विद् इति अयं धातुः उदुपदः नास्ति, इदुपदः वर्तते। अतः विकल्पेन कित्वनिषेधः न भवति, सर्वदा कित्वनिषेधः एव भवति। पुगन्त इति प्राप्तः गुणः इति च इत्यनेन निषिध्यते। अग्रे भाव इत्यादि किं, भावकर्मणोः इति किं? भावकर्मणोः इति सूत्रे पदं नास्ति चेत् सूत्रस्वरूपम् एवं भवति उदुपदात् अन्यतरस्याम् इति। कः अर्थः? उदुपदात् परा सेण्निष्ठा वा किन्न स्यात् इति सूत्रार्थः। तदानीं रुचितं कार्षापणम् इत्यत्र रुचिर् इति धातुः, रुचिर् इति धातोः त प्रत्ययः इडागमः रुच् इत इति अस्ति। इदानीम् अत्र पश्यतु, रुच् इत इति स्थिते इदानीं रुच् इत इति स्थिते इदानीम् उदुपदः अस्ति रुच् इत्यत्र। अतः उदुपदात् परा सेण्निष्ठा वा किन्न स्यात् इति अत्रापि विकल्पेन कित्वनिषेधः स्यात्। रोचितं रुचितम् इति रूपद्वयं स्यात्। तन्मा भवतु इत्येतदर्थं भावादिकर्मणोः इति उच्यते। भावादिकर्मणोः इति उक्तत्वात् अत्र यः क्त प्रत्ययः वर्तते रुचधातोः विहितः सः कर्मणि वर्तते इति कृत्वा अत्र कित्वं विकल्पेन न भवति, नित्यं कित्वम्। अतः पुगन्त इति प्राप्तः गुणः इति च इत्यनेन निषिध्यते। रुचितं कार्षापणम्। अग्रे नक्त्वा सेट् इति सूत्रात् सेट् इति कुतः इति प्रश्नः। सेट् इति नानुवर्तते चेत् सूत्रार्थः इत्थं फलति उदुपदात् परा भावादिकर्मणोः निष्ठा वा किन्न स्यात् इति। तदानीं कृष्टम् इत्यत्र दोषः। तथा हि अत्र कृष् इति धातुः तस्मात् क्त प्रत्ययः कृष् त ष्टुत्वं कृष्टम् इति रूपं सिद्धम्। इदानीं कृष् इति धातौ उपधायाम् उत् वर्तते। ततः उदुपदात् परा भावादिकर्मणोः भावे अयं प्रत्ययः क्त प्रत्ययः कृतः निष्ठा वा किन्न स्यात् इति अत्रापि विकल्पेन कित्वं स्यात्। अतः विकल्पेन न नित्यमेव कित्वं भवतु इत्येतदर्थं सेट् इति उच्यते। सेट् इति उक्तत्वात् अयं तु न सेट् अयम् अनिट्। अतः नित्यं कित्वनिषेधः नित्यं कित्वं भवति इति चेति गुणनिषेधः नित्यं भवति। कृष्टम् इति रूपम्। षड्विकरणेभ्यः एव इष्यते इति अग्रे वार्तिकमस्ति। षड्विकरणः कुत्र भवति? भ्वादिगणे एव भवति। अतः भ्वादिगणे ये धातवः सन्ति तेषां विषये एव अयं विधिः इदं सूत्रं प्रवर्तते। अन्यत्र तु अस्य सूत्रस्य प्रसक्तिः नास्ति इति वार्तिककारः शिक्षते। तेन इह न बुध्यतेः बुधितं बुध परिवेष्टने इति अयं धातुः दिवादिगणे पठितः। तत्र बुध त इति स्थिते इडागमे बुध इत बुधित इति जातम्। इदानीम् उदुपदात् भावादिकर्मणोरन्यतरस्याम् इति सूत्रस्य यो यः नियमः सः सर्वोऽपि अत्र प्रवर्तते। बुध उपदायाम् उत् अस्ति, तस्मात् परे भावे क्त प्रत्ययः वर्तते, सेट् अस्ति, निष्ठा अस्ति। अतः विकल्पेन कित्वं प्राप्नोति। प्राप्ते षड्विकरणेभ्य एव इष्यते इति वार्तिकात् अयं षण्विकरणः इति कृत्वा अत्र
विकल्पेन कित्वं न भवति किन्तु नित्यं कित्वं भवति इति च इत्यनेन गुणनिषेधः भवति बुद्धितम् इति रूपं सिद्ध्यति। अग्रे सूत्रं निष्ठायां सेटि इति। निष्ठायां सेटि इति पदच्छेदः द्विपदं सूत्रं। निष्ठायाम् इति निष्ठा इत्यस्य सप्तमी विभक्ति एकवचनं, सेटि सेट् इटासः इति सेट् तस्मिन् सेटि सप्तमी विभक्ति एकवचनं। नेरणिटि इति सूत्रात् नेहे इति अनुवर्तते। नेरणिटि इति सूत्रात् नेहे इति अनुवर्तते। आतोलोप इति च इति सूत्रात् लोपः इति अनुवर्तते। अत्र नेरणिटि इति अनिटि इति निषेधे प्राप्ते इदं सूत्रम् आरब्धं निष्ठायां सेटि इति। अत्र सूत्रस्य अर्थः नेर्लोपः स्यात् इति। भू इति धातुः, भूसत्तायाम् इति धातुः, तस्मात् हेतुमति च इति सूत्रेण निच् भू निच् भू इ। इदानीं भू इ इति स्थिते अचोण्यणिति इत्यनेन वृद्धिः भौ इ भावी इति जातम्। सनाद्यन्ता धातवः इति सूत्रेण भावी इत्यस्य धातुसंज्ञा विधीयते। ततः इदानीं क्ता प्रत्ययः निष्ठा इति सूत्रेण भावी त इति अस्ति। भावी त इति स्थिते आर्धधातुकस्य इड्वलादेः इति सूत्रेण इडागमः भावी इत इति जातम्। इदानीम् अयं सेट् जातः, इट् अस्ति तत्र, अतः निष्ठायां सेटि। निष्ठायां सेटि परे नेर्लोपः स्यात् इति भावी इति इकारस्य लोपः। भाव इ त भावित भावितः, एवमेव भावितवान् इति रूपम्। इदानीं टु ओष्वी इति धातुः वर्तते। टु ओष्वी इति धातोः निष्ठा इति सूत्रेण क्ता प्रत्ययः। टु ओष्वी अनुबन्धलोपे श्वी श्वु इति वर्तते। श्वु त। इदानीं श्वीदितो निष्ठायाम् अर्धधातुकस्य इड्वलादेः इत्यनेन इडागमः प्राप्तः। श्वीदितो निष्ठायाम् इति सूत्रेण अयं श्वी धातुः इति कृत्वा इडागमः निषिध्यते। श्वी त इति आसीत्, श्वीदितो निष्ठायाम् इत्यनेन अर्धधातुक इति प्राप्तः इडागमः अनेन निषिध्यते। निषेधे श्वी त इति अस्ति। अयं त कित् कित्वात् गृहिज्यावैव्यधिवष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च इति सूत्रेण सम्प्रसारणं भवति। सम्प्रसारणे वकारस्य सम्प्रसारणम् उकारः। किं जातं श्वी इत्यत्र शु उ इ सम्प्रसारणात् चेति पूर्वरूपं, पूर्वरूपे शु इति जातम्। इदानीं हलः इति एकं सूत्रमस्ति। हल उत्तरस्य सम्प्रसारणस्य इको दीर्घस्यात् इति दीर्घः शूत। अयम् ओदित् टु ओष्वी गतिवृद्ध्योः इति धातुः अत्र स्वीकृतः। अतः ओत् इत्यस्य सह ओदित्, अयं धातुः ओदित् इति कृत्वा ओदितश्च इति सूत्रेण निष्ठातकारस्य नकारः आदेशः भवति शूनः। अग्रे दीपिदीप्तौ इति दीपिदीप्तौ मया पूर्वं भावे किम् उदुपदात् भावति कर्मणोरन्यतरस्याम् इति सूत्रे भावे इत्यादि किं रुचितं कार्षापणम् इत्यत्र रुचितम् इत्यत्र कर्मणि क्ता इति उक्तं। कर्मणि न रुचदीप्तौ इति धातुः गत्यर्थाकर्मक इति सूत्रेण कर्तरिक्तः कश्चन अंशः मया त्यक्तः आसीत्। अस्तु, अग्रे किं जातं दीप्तः इति। दीप्तः इत्यत्र दीपिदीप्तौ इति धातुः। दीपिदीप्तौ इति धातोः अयं दिवादिगणे पठितः। दीपीदीप्तौ ईदित्, अतः ता प्रत्यये इडागमे प्राप्ते श्वीदितो निष्ठायाम् इति सूत्रेण ईदित् इति कृत्वा इडागमः न भवति। दीप्तः। एवं गुः इति धातुः। गुः इति धातोः निष्ठाक्तः प्रत्यये गुः त इति स्थिते। इदानीम् अत्रापि अर्धधातुकस्य इड्वलादेः इत्यनेन इडागमे प्राप्ते अयम् ऊदित्, अतः ऊदितो वा इत्यनेन निष्ठायां
त्वा प्रत्यये निषेध विकल्पेन इडागमः विधीयते। अतः यस्य विभाषा इति सूत्रेण यस्य क्वचित् विभाषया विहितः ततः निष्ठायाः इण् स्यात् इति अत्र इडागमः निषिध्यते। इडागमनिषेधे गुः ता कोढः इत्यनेन गुः इति हकारस्य ढकारः गुढ ता इदानीं झषस्ततोर्दोधः गुढ ध इदानीं ष्टुत्वं गुढ ढ ढोडे लोपः गूढ ढलोपे पूर्वस्य दीर्घोणः गूढः। वनु तनु वनु इति धातुः वनु इति धातोः अयम् उदित् अतः उदितो वा इत्यनेन विकल्पेन त्वायाम् इडागमः विहितः अतः अत्र नित्यम् इडागमः निषिध्यते। वन ता इति स्थिते इदानीं अनुदात्तोपदेशवनिति तनु इत्यादीनाम् अनुनासिकलोपो झलिक् इति सूत्रेण नकारस्य लोपः वतः। एवमेव तनुविस्तारे इति धातोः ततः इति। ततः इत्युक्ते तत् इति शब्दात् तसिल् प्रत्यये ततः इति न। तदनन्तरं पतलृगतौ इति धातुः पतलृगतौ इति धातोः क्ता प्रत्ययः निष्ठा इति सूत्रेण पत् ता इति वर्तते। इदानीम् इडागमः अर्धधातुक इति पतिता पतितम् इति रूपं साध्यते। अत्र कश्चन विचारः वर्तते। पतलृगतौ इति यः धातुः वर्तते तत्र तनिपति दरिद्राणाम् उपसंख्यानम् इति सनि सन् प्रत्यये अस्य धातोः परे इडागमः विकल्पेन विधीयते। अतः अयं वेट् धातुः चेत् निष्ठायां यस्य विभाषा इत्यनेन यस्य विभाषा इति सूत्रेण इडागमः निषिध्यते। तर्हि पतिता इति रूपं कथम् इति सन्देहः। अत्र समाधानमुच्यते पतेः सनि वेट्कत्वात् नाम तनि पति दरिद्राणाम् उपसंख्यानम् इति वार्तिकेन वेट्कत्वात् इडभावे प्राप्ते यस्य विभाषा इत्यनेन समाधानमुच्यते द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति एकं सूत्रमस्ति। द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति सूत्रे द्वितीयाश्रितातीतपतित इति पतलृ धातोरेव त प्रत्यये इडागमः पाणिनिना कृतः। अतः इडागमस्य निपातनात् पत धातोः त प्रत्यये इडागमः भवति। यद्यपि न भवति यस्य विभाषा इति निषेधः भवति तथापि द्वितीयाश्रितातीत इत्यादि सूत्रनिर्देशात् पाणिनिना इडागमः कृतः निपतितः तत्र इति कृत्वा इडागमः भवति पतितः अथवा इति एकं समाधानं। द्वितीयं से सिचि कृत छ्रत छ्रद त्रिद नृतः इति एकं सूत्रमस्ति। सकारादि अर्धधातुकप्रत्यये परे अत्र ये धातवः सन्ति तेभ्यः परे सकारादिर्र्धधातुकस्य इडागमः विधीयते विकल्पेन। कृति छेदने इति धातुः चिरति हिंसाश्रन्थनयोः इति धातुः नृति गात्रविक्षेपे इति धातुः। एते त्रयः अपि धातवः ईदितः सन्ति। अतः एतेभ्यः निष्ठा प्रत्यये एते ईदितः इति कृत्वा श्विदितो निष्ठायाम् इत्यनेन इडागमः निषिध्यते। ईदितः एते धातवः एवं सिद्धे इदानीम् अत्र से सिचि कृत इति कृन्तत्यादीनाम् ईदित्वेन अनित्यत्वज्ञापनाद्वा कृति चिरति इति एते त्रयः धातवः ईदितः। अतः श्वीदितो निष्ठायाम् इति इण् निषेधार्थम् ईदित्करणं कर्तव्यम्। यद्यपि से सिचि इति सूत्रेण इडागमः विकल्पेन विधीयते चेत् अन्यत्र क्वचित् विकल्पेन इडागमः विधीयते चेत् निष्ठायां यस्य विभाषा इत्यनेन नित्यम् इडागमः निषिध्यते। एवं निषेधे सिद्धे ईदित्करणस्य आवश्यकता नास्ति। अतः ईदित्करणात् ज्ञायते किम्
विकल्पेन यत्र इडागमः विधीयते सः तस्य यस्य विभाषा इत्यत्र इडागमनिषेधः विकल्पः इति। तेन पत् धातोः तेन वार्तिकेन यत्र इडागमः विकल्पेन विहितः सनि तनि पति दरिद्राणाम् उपसंख्यानमिति वार्तिकेन इडागमः सनि विकल्पेन विहितः। अतः यस्य विभाषा इत्यत्र इदानीं नित्यम् इडागमनिषेधः भवति इति वक्तुं न शक्यते, तस्य अनित्यत्वात्। अतः इडागमः भवति इति अनेन ज्ञाप्यते। सेसिच् इति वेट्कत्वात् सिद्धे क्रन्तत्यादीनाम् ईदित्वेन अनित्यत्वज्ञापनात्वा इति। तेन धावितमिभराज धिया इत्यादि यस्य विभाषा इत्यादि सिद्धं। तथा हि धावितमित्यत्र धूय् इति धातुः स्वरति सूति सुयति धूय् ऊदितो वा इति सूत्रेण क्वचित् इडागमः धूय् धातोः विकल्पेन विधीयते। तर्हि इदानीं धूय् धातोः निष्ठा क्त प्रत्यये इडागमः न भवत्येव, किन्तु काव्यप्रयोगः वर्तते धावितमिति। धू इ इति अस्ति, धावितमिति कथम् इति चेत् नाम स्वरति सूति सुयति धूय् उदितो वा इति इडागमः विकल्पेन विहितः। इदानीं विकल्पेन विहितस्य इडागमस्य अन्यत्र निष्ठाक्त प्रत्यये यस्य विभाषा इति सर्वदा निषिध्यते इति नास्ति, क्वचित् निषिध्यते, अनित्यत्वं तस्य। अतः यस्य विभाषा इति सूत्रं न प्रवर्तते चेत् इडागमः भवति, धावितम् इति रूपं सिद्ध्यति। तदनन्तरं यस्य विभाषा दरिद्रा इति वर्तते, दरिद्रा धातुः, दरिद्रा धातुः क्ता प्रत्ययः। इदानीं दरिद्रा इति धातुः किं भवति, तनेपति दरिद्राणाम् उपसंख्यानम् इति इडागमः विकल्पेन विधीयते दरिद्रा धातुः अन्यत्र सनि। अतः इदानीं यस्य विभाषा इत्यनेन निषेधे प्राप्ते, इडागमनिषेधे प्राप्ते अत्र इडागमः वक्तव्यः। अतः यस्य विभाषा इत्यत्र एकाच इत्येव, एकाच धातु यस्य विभाषा यत्र क्वचित् विभाषया इड्विहितः ततः एकाचः परस्य धातोः निष्ठायाः इण्णः स्यात् इति एवं वक्तव्यं। दरिद्रा इत्यत्र अनेकाचकः अयं धातुः, अतः इडागमनिषेधः न भवति, इडागमः भवति, दरिद्रितः इति रूपं सिद्ध्यति। अग्रे सूत्रं क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरुद्धपाण्डबाडानि मन्थमनस्तमसत्ताविस्पष्टस्वरानायासभ्रशेषु इति। द्विपदम् इदं सूत्रं। क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरुद्धपाण्डबाढानि मन्थमनस्तमसत्ताविस्पष्टस्वरानायासभ्रशेषु इति पदच्छेदः। द्विपदं सूत्रम्। क्षुब्धश्च स्वान्तश्च ध्वान्तश्च लग्नश्च म्लिष्टश्च विरुद्धश्च फाण्टश्च बाढश्च इति एतेषाम् अष्टानाम् इतरेतर योगद्वन्द्वात् प्रथमा विभक्ति बहुवचनं क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरुद्धपाण्ठबाढानि इति। नपुंसकलिङ्गेपि वक्तुं शक्यते, क्षुब्धञ्च स्वान्तञ्च ध्वान्तञ्च लग्नञ्च म्लिष्टञ्च एवम्। अग्रे मन्थश्च मनश्च तमश्च सक्तश्च अविस्पष्टञ्च स्वरश्च अनायासश्च भ्रशंच इति एतेषाम् अष्टानाम् इतरेतरयोगद्वन्द्वात् सप्तमी विभक्ति बहुवचनं मन्थमनस्तमसत्ताविस्पष्टस्वरानायास भ्रशाः तेषु भ्रशेषु इति। यथासङ्ख्यम् अत्र अन्वयः। क्षुब्धादीनि अष्टौ अनिट्कानि निपात्यन्ते समुदायेन मन्थादिषु वाच्येषु। यथासङ्ख्यम् अन्वयः।
यथा मन्थः अग्रे उच्यते किं क्षुब्धः मन्तश्चेत् स्वान्तः मनश्चेत् ध्वान्तः तमश्चेत् लग्नः सक्तश्चेत् अविस्पष्टः म्लिष्टः ग्लिष्टः अविस्पष्टश्चेत् विरुद्धः स्वरश्चेत् फाण्टः अनायासश्चेत् बाठः भृशश्चेत् इति एवं पश्यामः। अग्रे मन्थः द्रवद्रव्य संपृक्ताः सक्तवः मन्थः इति उच्यते। द्रवद्रव्य संपृक्ताः सक्तवः पिष्टाः चूर्णं द्रवद्रव्य संपृक्ताः सक्तवः मन्थः इति कथ्यते। एतत्तु याज्ञिक प्रसिद्धिरेव अत्र शरणीकर्तव्या इति व्याख्याकाराः लिखन्ति। अथवा मन्थनदण्डश्च, मन्थनदण्ड नवनीतानयनार्थं दध्नि यत् दण्डं स्थाप्यते तत् मन्थनदण्डश्च। तत्र किं भवति? क्षुब्धः मन्थश्चेत् क्षुभ संचलने इति धातु तस्मात् क्त प्रत्ययः क्षुभ ता क्त इडभावः निपात्यते ततः क्षुभ ता झषस्ततोर्दोधः इत्यनेन तकारस्य धत्वं क्षुभ धा। इदानीं क्षुभ इति दकारस्य भकारस्य जष्ट्वं जलां जश् झषि इत्यनेन जष्ट्वं क्षुब्धः मन्थश्चेत्। अग्रे स्वान्तं मनश्चेत् स्वनधातोः क्ता प्रत्ययः स्वन क्ता अर्धधातुक इति इडागमः प्राप्तः तदभावः निपात्यते। अनुनासिकस्य क्विझलोह्ङिति इति सूत्रेण उपदादीर्घः स्वान् ता इति जातं निपातनात् नेट् स्वान्त स्वान्तं मनः स्वान्तं हृन्मानसं मनः इति अमरः वर्तते। एवं ध्वान्तः इत्यत्र ध्वान्तं तमश्चेत् ध्वन शब्दे इति धातोः क्ता प्रत्ययः ध्वन क्ता अनुनासिकस्य कुज्झलोह् इति इत्यनेन उपदादीर्घः ध्वान् ता। इदानीं ध्वान् ता अनुस्वारः परसवर्णः इडागम अभावः निपात्यते ध्वान्तं तमश्चेत् अंधकारो अस्त्रियां ध्वान्तं तमिस्रं तमिरं तमः इति अमरः। अग्रे लग्नं लग्नं सक्तं संबद्धम् इत्यर्थः। लग् धातु लग् इति धातु लग् इति धातोः क्ता प्रत्ययः लग् ता इडभावः लग् ता। इदानीं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति तकारस्य नत्वं न भवति निष्ठानत्वमपि अनेन सूत्रेणैव निपात्यते। तेन लग् त इति आसीत् तकारस्य नकारः लग्न लग्नं सक्तम् इति। अग्रे म्लिष्टमविस्पष्टं म्लिष्टं म्लिष् इति धातु इडभावः व्रश्च भ्रश्च इत्यनेन म्लिष् इति शकारस्य षकारः म्लिष् ततः तकारेण ष्टुत्वं म्लिष्टम् अविस्पष्टं स्पष्टं नास्ति इत्यर्थः अतम्लिष्टम् अविस्पष्टम् इति अमरः। ततः अग्रे विरुद्धः इति रेभ्र शब्दे इति धातुः रेभ्र शब्दे इति धातुः तस्मात् त प्रत्ययः इडभावः जशस्ततोर्दोधः इति धत्वं विरुद्धः इति उपसर्गपूर्वक रिभ्र विरुद्धः विरिभ ता विरुद्धः जशस्ततोर्दोधः जष्टुं स्वरः म्लेच्छ रेभ्र अनयोः उपदायः इत्थमपि निपात्यते। म्लेच्छ रेभ्र अनयोः उपदायः इत्थं म्लिष्टम् इत्यत्र म्लेच्छ ता म्लिच्छ म्लिच्छ ता म्लिष् म्लिच्छ व्रश्च इत्यनेन षत्वं म्लिष् ता म्लिष्टम्। एवमेव रेभ्र विरुद्धः इत्यत्र रेभ्र धातोः क्ता उपदायाः इत्वं
विरिभ विरिभ ता झषस्ततोर्दोदः विरिभ धा विरिब्ध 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 स्वरः म्लेच्छ रेब्र अनयोः उपदायः इत्थमपि निपात्यते फाण्टम् अनायाससाध्यः कषाय विशेषः फाण्टम् फाण्टम् इत्यत्र फणधातुः ता प्रत्ययः इडागमः प्राप्तः अर्धधातुकः इति तदभावः अनेन सूत्रेण निपात्यते निष्ठातकारस्य तत्त्वञ्च निपात्यते निष्ठा तकार निष्ठा तस्य तत्त्वं किं जातं पण ता पण टा निष्ठातकारस्य असिद्धत्वात् असिद्धत्वात् अनुनासिकस्य कुज्झलोक् इति इत्यनेन दीर्घः पण इत्यत्र फाण् ट इदानीं ष्टुत्वं फाण्टं फाण्टं सम्यक् फाण्टम् इति अनायासकृतं फाण्टम् इति अमरः यत् वयं पिबामः इदानीम् एतन्नाम्नि एव बहिः मार्केट् मध्ये फाण्टम् इति पेयं द्रव्यं लभ्यते कश्चित् संस्कृतविद्वान् एव तस्य पेयस्य फाण्टम् इति नाम कृतवान् वा इति मे भाति कषायविशेषः फाण्टम् अनायाससाध्यः कषायविशेषः माधवस्तु नवनीतभावात् प्रागवस्थापन्नं द्रव्यं फाण्टम् इति वेदभाष्ये आह माधवाचार्यः किं वदति नवनीतभावात् यदि दध्नि दण्डं संस्थाप्य एवमेवं क्रियते तदा नवनीतात् प्राग् यः भावः वर्तते तादृश अवस्थापन्नं द्रव्यं यत् तस्य फाण्टम् इति नाम इति वेदभाष्यकारः माधवाचार्यः वेदभाष्ये वदति बाढं भ्रशं तत्र फाण्टम् इत्यत्र वेदभाष्ये यत् अश्रतम् अपिष्टं च कषायमुदकसंसर्गमात्रात् विभक्तरसम् ईषदुष्णं तत् फाण्टम् इति उच्यते इति वृत्तिकारः वेदभाष्ये तु तद्वै नवनीतं भवति घृतं वै देवानां फाण्टं मनुष्याणाम् इति शतपथब्राह्मण व्याख्यावसरे आह इति माधवः आह इति बाढं भृशं बाकृ प्रयत्ने इति धातोः ता प्रत्ययः इडभावः निपात्यते बाहु ता इदानीं कोढः बाढ ता झषस्ततोर्दोदः बाढ धा ष्टुनाष्टुः बाढ ढ डोडे लोपः बाढ बाढम् इति बाढं भृशम् इति अन्यत्र तु क्षुभितं क्षुब्धो राजा इति तु आगमशास्त्रस्य अनित्यत्वात् अन्यत्र तु क्षुभितम् इति क्षुब्धो राजा इति वर्तते कश्चन प्रयोगः तत्र कथम् इति चेत् आगमशास्त्रम् अनित्यं क्षुब्धः राजा राज्ञी क्षुब्धः इति वर्तते यद्यपि क्षुभितः राजा इति वक्तव्यम् आसीत् कथं क्षुब्धः इडभावः यद्यपि क्षुब्धस्वान्त इत्यादि सूत्रेण क्षुब्धं क्षुब्धः मन्तश्चेत् तदानीमेव क्षुब्धः इति इडभावः क्षुभितः राजा इति वक्तव्यं कथम् इति चेत् आगमशास्त्रम् अनित्यम् इडागमः खलु तद् अनित्यं एषु अर्थेषु अस्मिन् अर्थे एव इडागमः न भवति अन्यत्र तु भवति इति यदस्ति तत् अनित्यम् एवं च राज्ञि अपि इदानीम् इडभावः भवति तेन क्षुब्धः राजा इति भवति स्वनितं ध्वनितं लगितं म्लेच्छितं विरेभितं फणितं वाहितम् इति उदाहरणम् अत्र स्थगयामः श्रोत्रारन्ते च निर्गुण्यैर्महर्षिभिरः दिवं तुष्टूयमानोऽप्यगुणो विभुर्विजेते तराम्